पाणिनीय धात्वंतर निर्देशस्य भाषावैज्ञानिकं समीक्षणमिति। तत्र बहवः धातवः धात्वंतर निर्देशाः कृताः, यथा अस्थाने भू आदेशः, घ्रास्थाने जिघ्रादेशः। तेषां धात्वंतर निर्देशानाम् अष्टाध्यायीक्रमे कथंकारं भाषावैज्ञानिकं विश्लेषणं कर्तुं शक्यते इति अनुसन्धानपरकदृष्टिः काचित् मदीया। लघुना उपायेन महान्तं शब्दसंसारं स्व उरसि धारयत् पाणिनीयं व्याकरणं नितरां चमत्करोति चित्तं शब्दजालचिन्तनपरायणानाम्। तत्र बहुभिः उपायैः निर्दुष्टशब्दान्वाख्यानं सहजेन सरलया रीत्या प्रतिपादितं महर्षिणा। उपायेषु तेषु धात्वन्तरख्यापनमिति कश्चन उपायविशेषः प्रकल्पितः। यथा घ्राधातोः जिघ्रादेशः, पाधातोः पिबादेशः इति। आर्षवाङ्मये पाणिनीय व्याकरणे च प्रयुक्तापि केचन धातवः पाणिनेः सूत्रविषयाः न भवन्ति। तेषामेव साधुत्वाय अत्र धात्वन्तर साधनं क्रियते। अतो अत्र धात्वन्तर स्वरूप प्रदर्शन पूर्वकं धात्वन्तर साधनं सभेदं सप्रमाणं च प्रस्तूयते। यस्य धातुर्निष्पत्ति केनचित् अन्येन समानार्थक धातुना प्रदर्श्यते सः धातुः धात्वन्तरं भवति। पुरा घ्रा जिघ्र इति समानार्थकं धातुद्वयं लोकविदितम् आसीत्। कालान्तरे अनयोः जिघ्र इति धातुर्लुप्तप्रायो अभवत्। अतः पाणिनिः स्वधातुपाठे घ्रा इति धातुं पठति, जिघ्र इति धातुं च तद् आदेशरूपेण निर्दिशति। अत्र आदेशरूप जिघ्र धातुः धात्वन्तरम्। इदं धात्वन्तर साधनं कथम् इति प्रमाणम् अहं काशिका भरदत्त ग्रन्थेषु कथम् इति किञ्चित् प्रमाणम् अत्र सङ्गृहीतवान्। इदं धात्वन्तर साधनं सर्वादेशेन वर्णादेशेन आगमेन वर्णलोपेन वर्णविपर्ययेण स्वार्थिक प्रत्यययोगेन च सम्पाद्यते। सर्वादेशेन धात्वन्तर साधनं। सर्वादेशेन निष्पन्नाः धातवः धात्वन्तराणि भवन्ति। अत्र कञ्चित् प्रत्ययमाश्रित्य कस्यचित् धातोः स्थाने सर्वादेशो विधीयते। डॉक्टर रमाशंकर भट्टाचार्यः, डॉक्टर मंगलदेव शास्त्री पातंजल महाभाष्यं च सर्वादेश रूप धातून् धात्वन्तर रूपेण स्वीकुर्वन्ति। भट्टाचार्य मतानुसारेण आर्धधातुक प्रत्यय विषये येषां सर्वादेशानां विधानम् उपलभ्यते ते सर्वे स्वतंत्र धातवः सन्ति। पाणिनिना तु प्रक्रियालाघवाय एव ते स्थान्यादेश भावेन कल्पिताः। डॉक्टर मंगलदेव शास्त्री महोदयोपि अस्तेर्भू भ्रुवो वचिः इत्यादि सूत्रैर्विधीयमान आदेशान् स्वतंत्र धातुरूपेण कल्पयति। तन्मते पुरा अस भुवि भूसत्तायाम् इति उभयविध धातुसत्ता आसीत्। तयोश्च सर्वलकारेषु प्रयोगाः भवन्ति स्म। कालान्तरे अस् धातु प्रयोगः आर्धधातुके लुप्तो अभवत्। तत्स्थाने च तत्समानार्थको भूधातुः प्रयुक्तो अभवत्। अतः पाणिनिना आर्धधातुके अस्तेः भूरादेशं विधाय अयं लोकव्यवहारः प्रदर्शितः। भ्रुवो वचिः इति पाणिनिसूत्रविषयेपि तस्य इदमेव मतम्। पतञ्जलिरपि आदेशं शब्दान्तरत्वेन निर्दिशति। अत एवोक्तं तेन दाधाघ्वदाब् इति सूत्रव्याख्याने अथ युक्तं यन्नित्येषु शब्देषु आदेशाः स्युः बाढं युक्तं शब्दान्तरे इह भवितव्यं। तत्र शब्दान्तरे शब्दान्तरस्य प्रतिपत्तिर्युक्ता इति। काल प्रवाहे केषाञ्चित् धातूनां प्रयोगः केषुचित् प्रत्ययेषु पुरुषेषु वचनेषु च लुप्तो अभवत् इत्यत्र कानिचित् प्रमाणान्यपि लभ्यन्ते। न्यासपदमञ्जर्यादीनां मतेन भक्षणार्थक अदधातुः लुङि सनि च न प्रयुज्यते। अदनार्थको घस् धातुः आशिषि लिङि न प्रयुज्यते। व्यक्तवाक् अर्थको ब्रू धातुः आर्धधातुके न प्रयुज्यते। भट्टोजि दीक्षित मतेन प्रकथनार्थकः ख्या धातुः आर्धधातुके न प्रयुज्यते। परिभाषणार्थको वच धातुः कस्यचिन्मतेन अन्तिपरो न प्रयुज्यते, कस्यचिन्मतेन बहुवचने न प्रयुज्यते, कस्यचिन्मतेन झीपरे न प्रयुज्यते। पाणिनीयं व्याकरणम् अदेर्घस्लादेशं जग्ध्यादेशं च व्ययो वैरादेशं हन्तेर्वधादेशं अस्तेः भूरादेशं ब्रुवतेः वच्यादेशं आहादेशं च चक्षिणः ख्यायादेशं अजेर्विभावं श्रातेः श्रुभावं प्यायः पीभावं चायः कीभावं ह्रोः जिघ्रादेशं स्मोः धमादेशं सर्तेश्च धावादेशं निर्दिशति। एते आदेशाः सर्वादेशाः धात्वन्तराणि भवन्ति। घस्लादेशेन जग्ध्यादेशेन च धात्वन्तर साधनम्।
लुंसनोर घस्लु घयपोश्च बहुलं छन्दसि लिट्यन्यतरस्यामिति सूत्राणि घस्लुर्भावे अचि उपसंख्यानमिति वार्तिकं च लुङादि प्रत्ययेषु अद भक्षणे इति स्थाने घस्लादेशं निर्दिशन्ति। तेन अघसत् जिघत्सति घासः प्रघसः घस्तान् नूनं जघास प्रघसः इति प्रयोगाः निष्पद्यन्ते। अत्र विधीयमानो घस्लादेशः धात्वन्तरम्। पाणिनिः गणपाठे अदभक्षणे घस्लृ अदने इति उभयविधं समानार्थक धातुं पठति। अयं गणपाठो घस्लृ धातोः स्वतंत्र सत्तां प्रदर्शयति। अद्मरः घस्मरः इत्यत्र तच्छिलादि कर्तृषु अद घस धातुभ्यां क्मरच् इति प्रत्ययो विधीयते। सृघस्यधः क्मरच् इति सूत्रेण घसेर् यत् क्मरच् प्रत्ययो विधीयते तदप्यस्य प्रकृत्यन्तरत्वं प्रमाणयति। जिनेन्द्र बुद्धिमतेन घस् धातुः प्रकृत्यन्तरमेव घस्लादेश विधानञ्च ज्ञापकम्। तदुक्तं न्यासे ननु च घस्लृ अदे अदने इत्येतस्य जघास जक्षतुः जक्षुः इति भविष्यति। अद भक्षणे इत्यस्य आद आदतुः आदुः अस्ति घसिः प्रकृत्यन्तरम्। सृगस्यदः क्मरच् इत्यत्र क्मरच् विधानात्। तत् कथमिह लिटि विकल्प विधानम् घसे एतत् जिनेन्द्र बुद्धि तत् कथम इह लिटि विकल्प विधानम् घसेः प्रकृत्यन्तरस्य असर्व विषयत्व ज्ञापनार्थम्। तेन तस्य सार्वधातुक आर्धधातुके च यत्र लिंगं नास्ति वचनं च तत्र प्रयोगो न भवति। हरदत्तोपि पूर्वोक्तमतं समर्थयते। तदुक्तं पदमञ्जर्यां ननु सृघस्यदः क्मरच् इति वचनात् घसिः प्रकृत्यन्तरमस्ति। सत्यम् अदेः आत्सीत् अत्सिति अनिष्टं रूपं माभूत् इति योगारंभः इति। हरदत्तमतेन शपि परस्मैपदे लिटि वलादौ अर्धधातुके क्मरचि च घसेः प्रयोगो भवति, आशिषि च अस्य अप्रयोगः। तदुक्तं पदमञ्जर्यां प्रकृत्यन्तरस्य असर्व विषयत्व ज्ञापनार्थमिदं। तेन यत्र लिंगं वचनं वा नास्ति तत्र तस्य प्रयोगो न भवति। तत्र लृदित्करणं लुङि प्रयोगस्य लिंगं घसिश्च सान्तेषु इति अनुदात्त पाठो बलादौ आर्धधातुके सृघस्यधः क्मरच् इति वचनं क्मरचि भुवादौ परस्मैपदिषु पाठात् परस्मैपदे प्रयोगः इति। तदेवं घसेः प्रकृत्यन्तरत्वं पाणिनीयं सूत्रं गणपाठः न्यासवचनं पदमञ्जरि वचनं च प्रमाणम्। अत्र वयादेशेन धात्वन्तर साधनं वेयो वैः इति सूत्रं लिटिपरतो विकल्पेन वेयो वयादेशं निर्दिशति। तेन उवाय उवैथ उवय इति प्रयोगाः निष्पद्यन्ते। अत्र विधीयमानो वयादेशो धात्वन्तरम्। ग्रहिज्या वैव्यधि लिटि वैयो इति सूत्रयोः निर्दिष्टो वयधातुः एव अस्य धात्वन्तरत्वे प्रमाणम्। वयादेशस्य धात्वन्तरत्वाद् वयादेश विधायक सूत्रस्य अयमेव अर्थः कार्यः। वेयो वै वेयः स्थाने विधीयमानो वयादेशो धात्वन्तरं तच्च लिटि विकल्पेन प्रयुज्यत इति। एवं वधादेशेन धात्वन्तर साधनं हनो वध लिङि लुङि च आत्मनेपदेषु अन्यतरस्यां हनश्च वधः इति सूत्राणि हनो वा यद् वधश्च वक्तव्यः इति वार्तिकं च लिङादि प्रत्ययेषु हन्तिर्वधादेशं निर्दिशन्ति। तेन वध्यात् अवधीत् अवधिष्ठ वधश्चौराणां वध्य इति प्रयोगाः निष्पद्यन्ते। अत्र विधीयमानो वधादेशो धात्वन्तरम्। पाणिनीयं सूत्रं काशिकावृत्तिः हरदत्तः दीक्षितः हेमगणि प्रभृतयः वैयाकरणाश्च स्वतंत्र वधधातुमेव स्वीकुर्वन्ति। जनिबध्योश्च इति सूत्रे पाणिनिना वधधातुः स्वतंत्र वधधातुरूपेण पठितः। काशिकाकारोऽपि तथैव अङ्गीकुरुते। तदुक्तं काशिकावृत्तौ वधिः प्रकृत्यन्तरं व्यञ्जनान्तोऽस्ति तस्य अयं प्रतिषेधो विधीयते। भक्षकश्चेन्न विद्यते वधकोऽपि न विद्यते इति हि प्रयोगो दृश्यते। भूभावेन धात्वन्तर साधनं वचादेशेन आहादेशेन च धात्वन्तर साधनं। ब्रुवो वचिः इति सूत्रम् आर्धधातुक विषये ब्रुवेर्वचादेशं निर्दिशति। तेन वक्ता वक्तुं वक्तव्यम् इति प्रयोगाः निष्पद्यन्ते। अत्र वचिः आदेशो धात्वन्तरम्। धातुपाठे ब्रूयः व्यक्तायां वाचि वच परिभाषणे इति उभयविधः समानार्थको धातुः उपलभ्यते। अयं धातुपाठ एव वच्यादेशस्य धात्वन्तरत्वं प्रमाणयति। ब्रुवो वचिः इति सूत्रानुसारेण आर्धधातुके सर्वत्र ब्रूधातुस्थाने वचेः प्रयोगः आवश्यकः। परञ्च कुमारिलकृते तन्त्रवार्तिके उद्धृते व्रमणात् इति पदे
आर्धधातुकेपि नायं वचिः आदेशो दृश्यते। व्रवणात् इति पदं ल्युट् प्रत्ययान्तं। कुमारिलभट्टः पदमिदं साधु मन्यते। अत एव उक्तं तेन तन्त्रवार्तिके कार्त्स्न्येऽपि व्याकरणस्य निरुक्ते हीनलक्षणा बहवो यद् ब्राह्मणो व्रवणात् इति भ्रुवो वचिरिति वच्यादेशमकृत्वेव व्रवणात् इत्युक्तम्। तदेव अयं वचिरादेशो यत् स्वप्रवृत्तियोग्यस्थलेऽपि न प्रवर्तते तदेव अस्य धात्वन्तरत्वे प्रमाणम्। ख्यायादेशेन धात्वन्तर साधनम्। चक्षिङः ख्याय इति सूत्रम् आर्धधातुके चक्षिङः ख्यायादेशं निर्दिशति। तेन आख्याता आख्यातुम् आख्यातव्यमिति प्रयोगाः निष्पद्यन्ते। अत्र विधीयमानः ख्यायादेशः धात्वन्तरम्। चक्षिङः ख्याय इति सूत्रानुसारेण आर्धधातुके सर्वत्र चक्षिङः ख्यायादेशेन भाव्यम्। परञ्च दुर्जनाः संचक्ष्याः विचक्षणः पण्डितः नृचक्षा राक्षसा इत्यत्र ण्यत् अन अस् इति आर्धधातुकप्रत्ययेष्वपि नायं ख्यायादेशो दृश्यते। यदयं ख्यायादेशः स्वप्रवृत्तियोग्यस्थलेऽपि न प्रवर्तते तदेव तस्य धात्वन्तरत्वे प्रमाणम्। वार्तिककारस्तु वर्जने प्रतिषेधो वक्तव्यः असनयोश्च प्रतिषेधो वक्तव्यः इति वार्तिकाभ्यां पूर्वोक्तप्रयोगान् साधयति। न्यासकारो न ध्याख्याप्रूमूर्च्छिमदाम् इति सूत्रपठितख्याधातुना ख्या ख्या इति उभयविधधातुर्ग्रहणं करोति। तथा हि न्यासः ख्या प्रकथने चक्षिङः ख्याय इति च द्वयोरपि ग्रहणम् इति। न्यासकारस्य इदं व्याख्यानं ख्याख्ययोः ऐक्यं दर्शयति, येन चक्षिङः ख्यायादेशस्य धात्वन्तरं सिद्ध्यति। विभावेन धात्वन्तर साधनम्। अजेर्व्यघञपोः इति सूत्रं घञपं च वर्जयित्वा आर्धधातुके अजेर् विभावं निर्दिशति। अजिर इत्यत्र अजिर शिशिर शिथिर इति औणादिसूत्रेण अजधातोः किरच् प्रत्ययो निपात्यते। अयं किरच् प्रत्ययः आर्धधातुकः। अत्र आर्धधातुकेऽपि नायं विभावो दृश्यते। यदयं विभावः क्वचित् स्वप्रवृत्तियोग्यस्थलेऽपि न प्रवर्तते तदेव अस्य धात्वन्तरत्वे प्रमाणम्। भाष्येण काशिकया च संज्ञायां बाहुलकेन विभावः कल्प्यते। अत्र प्रमाणं बहुलं तणि इति भाष्यवचनं संज्ञा छन्दसो इति वक्तव्यमिति काशिकावचनं च। विभावस्य धात्वन्तरत्वे अजेर्व्यघञपो इति सूत्रस्य अयमेरर्थः कर्तव्य। अजेर्विधीयमानो विभावो धात्वन्तरं तच्च आर्धधातुके प्रयुज्यत इति। श्रुभावेन धात्वन्तर साधनम्। इतोपि उदाहरणद्वयं दत्त्वा विरमामि। श्रुभावेन धात्वन्तर साधनम्। श्रुतं पाके इति सूत्रेण तप्रत्यये परतः पाकार्थे श्राधातु स्थाने विकल्पेन श्रुभावो निपात्यते। परञ्च अयं श्रुभावो न सर्वत्र तप्रत्यये विकल्पेन लभ्यते। अयं श्रुभावः क्वचित् नित्यत्वेन लभ्यते क्वचिच्च सर्वथा तदभावो दृश्यते। श्रुतं क्षीरं श्रुतं हविः इत्यत्र नित्यमेव श्रुभावो दृश्यते। श्राणा यवागुः इत्यत्र च सर्वथा तदभावः। सूत्रार्थ विरुद्धा एते प्रयोगाः श्राद्धातोः श्रुभावस्य धात्वन्तरत्वं प्रकल्पयन्ति। पी भावेन धात्वन्तरमिति, एवं जिघ्रादेशस्य धात्वन्तरमिति, धमादेशस्य धात्वन्तरमिति, धावादेशस्य धात्वन्तरमिति, वर्णादेशेनापि धात्वन्तरत्वं साध्यते, वर्णविपर्ययेणापि धात्वन्तरत्वं साध्यते, स्वार्थिकप्रत्यययोगेनापि धात्वन्तरत्वं साध्यते इति एतावत् नमो वाकं प्रशास्य विस्तराद् विरम्रमीमि।